च बुद्धियाय च नमस्सोऽव्याय च प्रतिसन्ध्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च कल्याय च नमः सोऽव्याय चापसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय चासुरताय च नमः शूराय चावविन्दते च नमो वर्मिणे च वरूषिणे च नमो बिल्मिणे च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो वृषभे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेशुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः शुद्ध्याय च मत्याय च नमः कात्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वश्याय च नमो वश्याय च पश्याय च नमो मेघ्याय च विद्युत्याय च नमः वीर्याय च दप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वासुपाय च नमः सोमाय च रुद्राय च नमः स्ताम्राय चारुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्कीर्त्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च आधार्याय च नमः शक्याय च वेण्याय च नमः शिखत्याय च प्रभात्याय च नमः हिरण्याय च प्रभत्याय च नमः किमुक्षिलाय च क्षयनाय च नमः खपद्विने च पुलस्तये च नमो दोष्याय च कृत्याय च नमः स्तल्याय च केत्याय च नमः कात्याय च गर्भरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोभ्याय चोलभ्याय च नमः ऊर्ध्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो बहुरमाणाय चाभिन्नदे च नमः आकिलदे च प्रकिलदे च नमो अक्षिरेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणगेभ्यो नमो विषिन्वतेभ्यो नमः आनेहदेभ्यो नमः आमीभक्तेभ्यः द्रावे अन्धसस्पदे दरिद्रन्नीलोहित येषां पुरुषाणां येषां पशूनां मावेर्मा रोमो येषां किञ्चनाम मत् याते रुद्रशिवा धनो शिवा विश्वाहवेशजी शिवा रुद्रस्य वेशजी दयानो मृणजीवसे इमागुं रुद्राय तमसे कमर्दिने क्षयद्वीनाय प्रवरामहे मतिम् यदा नश्चमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नातुरं मृगानो रुद्रोतनो मयस्कृदिक्षयद्वीराय नमसा विवेमते यच्चञ्चयोच्चमनुरायते पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो गर्भकं मानवुक्षन्तमुदमानवुक्षितम् मानो वदीपितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रवामिदो वदीहविष्मन्तो नमसा विधेमते आराते गोग्नौदपूरुषग्ने क्षयद्वीराय सुन्नमस्मेते अस्तु रक्षा च नो अनिशदेव ब्रूयदा च नश्चद्भयच्छद्विवराः सुरिश्रुतं दत्त सदं युवानं मृगन्न भीममुपहत्नमुग्रम् मृगाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपवन्तु सेनाः परिणो रुद्रस्य हेतुर्मृणत्व परिद्वेषस्य दुर्मतिरगायो अवस्थिरामहमद्यस्तनुष्वमीन्वस्तोकाय तनयाय मृणय मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्तिम्बसान आचर विनाकम् बिभ्रदागहि विगिरित विलोदित नमस्ते अस्तु भगवः यास्ते सहस्रभुञ्जेतयोन्यमस्मन्निवहन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः ताशामीशानो भगवः पराचीनामुखाकृतिम् सहस्राणि सहस्रशो ये रुद्रादिभूम्याम्
शाभुं सहस्रयो जने वदन्मानि तन्मसी अस्मिन् महद्यन्नवे इन्द्रिक्षे भवादि नीलग्रीवा श्रीकण्ठाः शर्वाः क्षमाचराः नीलग्रीवा श्रीकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकाशक्तभद्दिनः ये अन्येषु विविद्यन्ति पात्रेषु विपतो जनाने ये पदाम्पतिरक्षय ऐलभृदायव्युधः ये दीतानि प्रचरन्ति शुकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्तिरे तेषागुं सहस्रयोजने वदन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं पातु वर्षविषभस्तेभ्यो दश प्राचीदशदक्षिणा दश प्रदीचीदशोदीचीदशोद्वाक्येभ्यो नमस्ते नो हृदयं दुदेयं विष्मो यच्च नो द्वेष्टितं बोधं वे ददामि प्रियं वरं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अपसूयोषधीषु यो रुद्रो विश्वा भुवना विरेश तस्मै रुद्राय नमो अस्तु तमुष्टुर्यस्विषुसुतन्वायो विश्वस्य क्षयति वेषजस्य यक्ष्वाहा महेशौ मनसाय रुद्रं नमोभिर्देवमसुरन्धुमस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजोऽयं शिवाभिमर्शनः एते सहस्रमयुधं पाशा मृत्यो मध्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तः तेनान्येनाभ्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो ఓక్షమే